ॐ वागीशाद्याः सुमनसः सर्वार्थानामुपक्रमे यन्नत्वा कृतकृत्यास्युस्तन्नमामि गजाननम् शारदा शारदाम्भोजवदना वदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिं सन्निधिं क्रियात् रामो राजमणिः सदा विजयते रामं रमेशं भजे रामेणाभिहता निशाचरचमू रामाय तस्मै नमः रामान्नास्ति परायणं परतरं रामस्य दासोऽस्म्यहम् रामे चित्तलयः सदा भवतु मे भो राम मामुद्धर येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः येन धौता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः गुरुरेव गतिः गुरुमेव भजे गुरुणैव सहास्मि नमो गुरवे न गुरोः परमं शिशुरस्मि गुरोः मतिरस्ति गुरौ मम पाहि गुरो श्रीगुरुभ्यो नमः। इकारान्तः पुल्लिङ्गः अग्निशब्दः अग्निः अग्नी अग्नयः हे अग्ने हे अग्नी हे अग्नयः अग्निं अग्नी अग्नीन् अग्निना अग्निभ्याम् अग्निभिः अग्नये अग्निभ्याम् अग्निभ्यः अग्नेः अग्निभ्याम् अग्निभ्यः अग्नेः अग्न्योः अग्नीनाम् अग्नौ अग्न्योः अग्निषु। एवं कवि मुनि विधि निधि इत्यादयः शब्दाः